हे चन्द्रचूडमदनान्तकशूलपाणि स्थाणु गिरीशगिरिजेशमहेशम्भो भूतेश भीतभयसूदनमामनाथम् संसारदुःखगहनाज्जगदीशरक्ष हे पार्वतीहृदयवल्लभचन्द्रमूले भूताधिपप्रमथनाथ गिरीशचाप हे वामदेवभवरुद्रपिनाकपाणे संसारदुःखगहनाज्जगदीश रक्ष हे नीलकण्ठवृषभध्वज पञ्चवत्र शर्व हे धूर्जटे पशुपते गिरिजापते माम् मां संसारदुःखगहनाज्जगदीशरक्ष हे विश्वनाथ शिवशङ्करदेवदेव संसारदुःखगहना वाणीश्वरान्थकरिपोहरलोकनाथ रक्ष वाराणसी पुरपते मणिकर्णिकेश वीरेशदक्षमखकालविभो गणेश सर्वज्ञ सर्वहृदयैकनिवासनाथ रक्ष श्रीमन्महेश्वरकृपामय हे दयालो हे व्योम भस्माङ्गरागनृकपालकपालमाल संसारदुःखगहनाज्जगदीश रक्ष कैलासशैलविनिवासवृषाकपेः मृत्युञ्जयत्रिनयनत्रिजगन्निवास नारायणप्रियमदापः शक्तिनाथ संसारदुःखगहनाज्जगदीशरक्ष विश्वेश विश्व भवनाशक विश्व विश्वात्मकृभुवन गुणाधिकेश हे विश्वनाथ करुणा दीन बंधो संसार दुख गहनाजगीशरक्ष गौरीविलासभवनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्यदुःखदहनाय नमः शिवाय इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्री श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ शिवनामावल्यष्टकं सम्पूर्णम्